मातः समस्तजगताम् मधुकैटभारेः पक्षाविहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि श्रितजनप्रियदानशीले श्रीवेङ्कटेशरचिते तव सुप्रभातम् मातः समस्तजगताम् मधुकैटभारेः पक्षाविहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि स्थितजनप्रियदानशीले श्रीवेङ्कटेशरचिते तव सुप्रभातम् मातः समस्तजगताम् मधुकैटभारेः पक्षाविहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि स्थितजनप्रियदानशीले श्रीवेङ्कटेशरचिते तव सुप्रभातम् मातः समस्तजगताम् मधुकैटभारेः पक्षाविहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि स्थितजनप्रियदानशीले श्रीवेङ्कटेशरचिते तव सुप्रभातम् मातः समस्तजगताम् मधुकैटभारेः पक्षाविहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि स्थितजनप्रियदानशीले श्रीवेङ्कटेशरचिते तव सुप्रभातम् मातः समस्तजगताम् मधुकैटभारेः पक्षाविहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि स्थितजनप्रियदानशीले श्रीवेङ्कटेशरचिते तव सुप्रभातम्।